Namo
विष्णो नमो नमः नमाभ्यः नमापतिभ्यो नमो नमः देभ्यो प्रपतिभ्यो नमो नमः आभ्यादिभ्यो विद्यते विष्णो नमो नमः उग्रभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो प्राणेभ्यो प्राणपतिभ्यो नमो नमो वृद्धेभ्यो वृद्धपतिभ्यो नमो नमो विरूपेभ्यो विरूपेभ्यो नमो नमः देनाभ्यः
Saudara
तदपरजाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मादिवो मे अस्तु सदाशिवो Puspani
कर्म बंधन
गौरी नारायणी नमस्ते चलो आगे चलते रहिए।